in Bhagavad Gita. Okay, so I want to make it a bit interesting. So I tuned it and I'm singing it with music. So Pandaji is here. So Sanskrit, I'm not very strong, but please apologize if there's a mistake. Next time it will be very good. Okay. So yeah. Okay, just a minute. न जायते नायं भूत्वा भविता मानभूयः नायं भूत्वा भविता मानभूयः अजो नित्यः शाश्वतोऽयं पुराणो अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे वासांसि जीर्णानि यथा विहाय वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि अन्यानि संयाति नवानि नैनं चिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं चिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमगाद्योऽहम् अप्रेत्यो शोष्येव च अच्छेदोऽत्यगमादोऽह्यम् अप्रेतो शोष्येव च नित्यः सर्वगतः स्थाणुलचलोऽयं सनातनः नित्यः सर्वगतः स्थाणुलचलोऽयं सनातनः
अव्यक्तोऽयमचिन्त्योऽयम् अङ्कायोऽयं चिन्त्योऽयम् अव्यक्तोऽयमचिन्त्योऽयम् अङ्कायोऽयं चिन्त्योऽयम् तस्मादेवं विदित्वैनं नानुसूचितुमर्हसि तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि ध्रुवं जन्ममृतस्य च व्याजस्ति ध्रुवं जन्ममृतस्य च तस्मादपरिहार्येति न त्वं शोचितुमर्हसि तस्मादपरिहार्येते न त्वं शोचितुमर्हसि न त्वं शोचितुमर्हसि. Thank you, thank you. Thank you. Sorry, I'm very scared to sing in front of Panda ji because this is all Sanskrit. Yeah. Excellent, excellent. Oh, thank you, thank you. Correct. Thank you. And this shows that there is no death for the soul. There is no death for the soul is everywhere, everywhere. So we are all goes to different bodies like garments. So chapter 2 of Bhagavad Gita. I tried my tuning. Okay, yeah. Thank you, thank you, thank you very much. Satishan, you already got the certificate from Sensei, but yet thank you for the unique approach. Now moving forward, I request Avyan Desai, Rahul Shinde and Yashmit Avinas for the next performance. You can do solo part. Only. Yes. Then last. Now I request their guide, their teacher, Ridhima Bahuguna. She is the trained professional and very talented. Thank you. Ready?
श्रीरामचन्द्र कृपालु भज मन हरण भव भयदारुणम् श्रीरामचन्द्र कृपालु भज मन हरण भव भयदारुणम् नवकञ्जलोचन कञ्जमुखकर कञ्जभारकञ्जारुणम् श्रीरामचन्द्र कृपालु भज मन हरण भव भयदारुणम् श्रीराम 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 कन्दर्प अगणित अमित छवि नवनीत नीरद सुन्दरम् कन्दर्प अगणित अमित छवि नवनीत नीरद सुन्दरम् पटपीतमानः तडितरुचि शुचि नौमि जनक सुधाकरम् पटपीतमानः तडितरुचि शुचि